येन अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमले शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थः व्युत्पन्नरूपसिद्धे वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् इष्टः पैकरबन्धः क्रियते अस्य ग्रन्थकारेण योगेन चित्तस्य पदेन वाचा मलं शरीरस्य वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अस्तु, गतसप्ताहे यदा सूत्राणां विषये चर्चां कुर्वन्तः स्मः। तत्र अनुबन्धेषु नाम प्रत्याहारसूत्रेषु अनुबन्धानां किं स्थानं, किमर्थं ते न गृह्यन्ते इत्यादि विचारः तत्र चर्चितः पूर्वः। इदानीम् एकः विलक्षणः विचारः चर्च्यते। किमिति, एते वर्णाः सन्ति ए ओङ् ऐ औज् इत्यादिषु, ए ओङ् ऐ औ इत्यादिषु सूत्रेषु एते चत्वारः वर्णाः ये सन्ति ते वर्णाः सदृशाः भासन्ते। केषां सदृशाः इति चेत् अकार इकाराणाम्, अकार इकारयोः अथवा अकार उकाराणाम् एवम् अन्येषां वर्णानां सादृश्यं किञ्चित् तस्मिन् एकारे ऐकारे च ओकारे औकारे च दृश्यते इति कृत्वा किं ते अपि अकार इकार अथवा अकार उकारादीनां वर्णानां ग्रहणं यत्र भवति तत्र एकारादीनामपि ग्रहणं भवति वा न वा इत्यादि विषये इयं चर्चा चर्च्यते अत्र। पश्यामः। आं महोदय। इदानीम् एकारः वर्तते। एकारे केषां वर्णानां समाहारः दृश्यते? अकार इकारयोः समाहारः इति ए आद्गुणः। वर्णादचि परे पूर्वपरयोः स्थाने गुण एकादेश इति कृत्वा अ इ इति मिलित्वा ए इत्यादेशः क्रियते। एवमेव अन्येषामपि वर्णानां समाहारः भवति। तद्यथा अ च ए च इति ऐ, अ च उ च इति ओ, अ च अश्च उश्च इति ओ, अश्च ओश्च इति औः। एवं कृत्वा एते वर्णाः समाहृताः सन्ति। अकार इकाराणां समाहारः एकारे, अकार एकारयोश्च समाहारः एकारे, एवं कृत्वा एते प्रसिद्धाः। केचन वर्णाः सन्ति यत्र वर्णान्तराः सन्ति, अन्ये वर्णाः सन्ति परं ते अप्रसिद्धाः। यथा ऋ इति वर्णः। ऋवर्णे तावत् अच्धर्मः कश्चन वर्तते, तदनन्तरं रेफश्रुतिरपि वर्तते। उभौ मिलित्वा तत्र ऋ इति वर्णः। ऋवर्णे रेफश्रुतिर्वर्तते। भवत् अस्ति वा न वा? ऋवर्णे रेफश्रुतिर्वर्तते। ऋ इति ऋकारे रेफस्य श्रवणं भवति। इत्युक्ते तत्र रेफः अस्ति इति अंशः ज्ञायते। एवमेव लृ इति यदा वदामः, तत्र लृ इति वा लृ इति वा यदा वदामः तत्र लकारस्य श्रुतिर्वर्तते। एवमेव दीर्घादिषु, दीर्घे प्लुते च किं भवति? अ च अश्च अश्च इति आ इति रूपम्। आकारे ह्रस्वस्य अवर्णस्य समाहारः वर्तते। ह्रस्ववर्णस्य एकस्य द्वितीयस्य च वर्णस्य समाहारे कृते तत्र आ इति अयं दीर्घः वर्णः आकारः। एवमेव प्लुते च। एवं स्थिते एतेषां सर्वेषामपि सन्ध्यक्षरम् इति नाम। ए इत्यस्य सन्ध्यक्षरम् इति नाम अस्ति, ऐ इत्यस्य अपि। कुतः? अत्र सन्धिः क्रियते इति कृत्वा।
यद्येवम् अस्ति स्थितिः तर्हि अग्रे केचन दोषाः केचन गुणाश्च सिद्ध्यन्ति। एवं स्थिते यदि एतस्य अङ्गीकरणं कुर्मः एवमस्ति स्थितिः इति चेत् वयम् अङ्गीकुर्मः तर्हि दोषाः अपि सन्ति गुणाश्च सन्ति। किं किम् इति पश्यामः। सन्ध्यक्षरस्थानाम् अवयवानाम् अवयवग्रहणे ग्रहणविचारः अवयवग्रहणे ग्रहणविचारः कथं यदि सन्ध्यक्षरस्थानाम् अवयवानाम् अत्र ये सन्ध्यक्षराणि सन्ति यानि सन्ध्यक्षराणि सन्ति तेषु ये अवयवाः सन्ति एकारे अकार इकारः अकारः इकारश्च इति ये ऐकारे अकारः एकारश्च इति एवं यदि अवयवानाम् अवयवग्रहणके शास्त्रे किम् एतेषां ग्रहणं भवति वा न वा भवितव्यं वा न वा इति विचारः क्रियते। तत्र अकारादयः वर्णाः अनेक अवयवाः इष्यन्ते। तस्यादित उदात्तमर्धह्रस्वम् इत्यादि वचन। तस्यादित उदात्तमर्धह्रस्वम् इति सूत्रम् अस्माभिः श्रुतमेव। तस्यादित उदात्तमर्धह्रस्वम् एकश्रुतिदूरात् सम्बुद्धौ कुत्र अस्ति इदं सूत्रम्? तस्यादित उदात्तमर्धह्रस्वम् प्रथमाध्याये द्वितीये पादे कस्मिन् विषये उक्तमस्ति इदं सूत्रम्? तस्यादित उदात्तमर्धह्रस्वम् कोऽसौ विषयः? तस्यादित उदात्तमर्धह्रस्वम् इति सूत्रस्य कोऽयं विषयः इति चेत् यत्र स्वरितः उच्यते। स्वरितः इत्युक्ते किम्? समाहारस्वरितः। श्रूयते वा? हरि ओम्। आम् श्रूयते महोदय। श्रूयते। समाहारस्वरितः इत्युक्तं यत्र उदात्तत्वम् अनुदात्तत्वं च समाह्रियते तत्र स्वरितत्वं तस्य धर्मः स्वरितधर्मः इत्युक्त्वा तत्र चर्चा कृता। तत्र उदात्तस्य अनुदात्तस्य च समाहारः भवति। तत्र कुत्र उदात्तत्वं कुत्र च अनुदात्तत्वम् इति विषये इदं सूत्रम् उक्तं। तस्य आदितः उदात्तम् अर्धह्रस्वम् इति। स्वरितत्वं यत्र भवति तत्र तस्य वर्णस्य आदिमो भागः यः भवति तत्र उदात्तत्वम् अन्तिमः भागः यः भवति तत्र अवशिष्टभागस्य अनुदात्तत्वं च इति कृत्वा तत्र वर्णस्य अवयवत्वपरिकल्पनं कृतम्। एकस्मिन्नेव वर्णे अवयवविभागः कृतः, स अङ्गीकृतः। एवं च कृत्वा इदं सूत्रं ज्ञापकं यदत्र वर्णानां ये अवयवाः सन्ति ते अवयवग्रहणेन गृह्यन्ते इति। यदि गृह्यन्ते तर्हि कथं गृह्यन्ते? केषाञ्चित् वर्णानां केचन अवयवाः वर्णान्तरसरूपाः सन्ति। तद्यथा ऋकारे रेफः, लृकारे लकारः, एकारे च ऐकारे च अकार इकारौ, ओकारे च औकारे च अकार ओकारौ, दीर्घादिषु ह्रस्वाः। एवं स्थिते किं भवति? अत्र एकः प्रसङ्गः प्रदर्श्यते। सवर्णदीर्घप्राप्तिः इति। अग्ने इह इति प्रसङ्गः। अग्नेः इति एकम् उदाहरणम्। अग्ने इह इत्यत्र कथं विभागः क्रियते? अग्ने इह इत्यत्र एकारस्य अ प्लस् इ इत्येवं विभागः कर्तुं शक्यते। एवं खलु? अग्ने प्लस् इह इति स्थिते अग्ने इति एकारम् एवं विभागं कर्तुं शक्यते। अ प्लस् इ इति एवं विभागे कृते किं भवति? अ च अश्च इश्च इति कृत्वा इह इति परतः किं भवति? इकारस्य ईकारस्य च मध्ये सवर्णदीर्घप्राप्तिर्भवति। अग्ने इह इति स्थिते किम् इष्टं? किं भवति रूपम् अग्ने इह इत्यस्य? अग्ने इह इति उदाहरणे अग्न इह इति प्रकृतिभावः भवति वा अत्र? अग्निः अग्निः अग्नयः इदुतौ च सप्तम्यर्थे
ईदूदे द्विवचनं प्रगृह्यम्, अत्र द्विवचनं नास्ति। हे अग्ने। अस्तु क्षम्यताम्। अत्र किं भवति, एकारस्य अयादेशः इष्टः। अत्र अग्नयः इति प्राप्तिः। एकारस्य एचोयवायवः इति कृत्वा अयादेशः भवति। अयादेशे कृते एकारस्य च लोपे अग्नयः इति रूपम्। अग्नयः इति रूपम् इष्टं, परन्तु एवं स्थिते अग्ने इह इति स्थिते किं भवति, एकारे इकारः वर्तते इति कारणेन इह इति इकारे परतः पूर्वपरयोस्थाने दीर्घ एकादेशः प्राप्नोति। अग्न ईह इति भवति। अग्न ईह इति भवति। तदनन्तरम् अग्न इत्यत्र अकारः वर्तते, ईह इत्यत्र ईकारस्य वर्तते, आद्गुणः इति कृत्वा अग्नेः इति अनिष्टं रूपं भवति। इष्टं किम्, अग्न इह इति रूपम् इष्टम्। अयादेशः अत्र इष्टः, परन्तु तद् न भवति। वर्णे एकारे इकारः अस्ति इति कारणेन सवर्णदीर्घस्य प्राप्तिर्भवति। एवमेव वायोदकम् इत्यत्र वायो प्लस् उदकम् इति अस्ति। वायो प्लस् उदकम् इति स्थिते वायो इत्यत्र योऽयम् ओकारः वर्तते, तं यदि एवं विभजामः अकारः उकारः इति, तत्र उदकम् ऊदकम् इति कृत्वा अनिष्टं रूपं सिद्ध्यति। एतत् ग्रहणे किमिति, ओकारे अवयवग्रहणं यदि गृह्यते, ओकारे उकारः इति एकः अवयवः, अकारश्च अवयवः, एकारे अकारः इकारः इति एतौ अवयवौ इति एवं कृत्वा यदि अवयवग्रहणं गृह्यते तर्हि दोषाः भवन्ति। तस्यादित उदात्तमर्धह्रस्वम् इति श्रवणात् इति सूत्रस्य सूत्रकरणात् सूत्रकारेण ज्ञापितम्। अत्र वर्णेषु अवयवविभागः कर्तुं शक्यते, अवयवविभागः साधु एव इति सूत्रकारेण ज्ञापितम्। यदि सूत्रकारः एवं शास्ति, तस्यादित उदात्तमर्थह्रस्वम् इति सूत्रेण वर्णेषु एते अवयवाः ये सन्ति ते पृथक् अवयवरूपेण गृह्यन्ते इति यदि चेत् भवति, तर्हि एतादिषु अत्र स्थले दोषः भवति, सवर्णदीर्घप्राप्तिर्भवति। यत्र इष्टं नास्ति तत्र सवर्णदीर्घस्य प्राप्तिर्भवति इति एकः दोषः। अवगतं वा? आं महोदय। अपरं दोषं पश्यामः, तुक् प्राप्तिः। तुक् इति आगमः कश्चित् वर्तते। यदि इकारः इकारश्च इति ईकारः दीर्घः, यदि एवं दीर्घस्य विभागम् एवं कुर्मः चेत्, ईकारम् ऊकारञ्च यदि एवं विभजामः तर्हि किं भवति, आलूय प्रलूय इत्यादिषु स्थलेषु तुक् प्राप्नोति। आलूय इति कथम्, आल् आङ् उपसर्गपूर्वक लूञ् छेदने इति धातुः, तदनन्तरं ल्यप् प्रत्ययः, त्वा प्रत्ययः, त्वा इत्यस्य लबादेशः, आलूय। इदानीम् आलूय इति ऊकारं यदि उश्च उश्च इति कृत्वा ऊ इति एवं विभजामः तर्हि किं भवति, उत्तरखण्डे एकः ह्रस्वः उकारः अस्ति इति कृत्वा तमाश्रित्य ह्रस्वस्य प्रतिकृति तुक् इति तुगागमः प्राप्नोति। अत्र आल् उ च उ प्लस् य इति एवं स्थिते यकारः अपि अस्ति, कृच्च अस्ति। इदानीं ह्रस्वस्य उत्तरभागस्य उकारस्य ह्रस्वस्य किं भवति, तुगागमः प्राप्नोति। एवं च आलूत्य प्रणीत्य इति एवं सिद्ध्यति। एतत् अनिष्टम्, एतच्च इष्टं नास्ति। आलूत्य प्रणीत्य इति रूपम् इष्टं नास्ति। किं रूपम् इष्टम्, आलूय प्रलूय इत्येव रूपम् इष्टं। तत्र तुगागमप्रसङ्गः भवति। यदि वर्णेषु एते अवयवाः ये सन्ति, वर्णावयवाः सन्ति, ते अवयवग्रहणेन यदि गृह्यन्ते, अयं ह्रस्वः इति इत्येवं रूपेण यदि तेषां ग्रहणं भवति, इकारस्य अकार एकारे इकारस्य इत्वरूपेण ग्रहणं, दीर्घादिषु ह्रस्वत्वेन ग्रहणं यदि चेत् क्रियते तर्हि एते दोषाः सम्पद्यन्ते। अवगतं वा? अत्र तुग्रूपः तुक्प्राप्तिरूपः अपरः दोषः। अन्यः
ऐस् प्राप्तिः। ऐस् कुत्र भवति? अतोभिस ऐस् इति सूत्रम्। अतोभिस ऐस् श्रुतं स्यात् सर्वैः। अतोभिस ऐस् इति कुत्र भवति? रामैः, गोविन्दैः, रामेण रामाभ्यां रामैः, तृतीया विभक्तौ बहुवचनं रामैः। एवं खट्वाभिः इति एकं रूपं। खट्वाभिः इत्यत्र किं भवति? खट्वा इति आकारान्तं पदं खट्वा इति। अत्र आकारः यदि दीर्घः, यदि ह्रस्वश्च इति दीर्घः इत्येवं रूपेण विभज्यते तर्हि खट्वा इत्यत्र उत्तरखण्डे विद्यमानः अकारः ह्रस्वः अथवा अकारः इति कृत्वा तस्मात् परस्य भिसः ऐस् भावः प्राप्नोति। रामैः इत्यत्र राम इत्यत्र मकारोत्तरः अकारः ह्रस्वः अकारः, तदनन्तरं विद्यमानस्य भिसः ऐस् भावः प्राप्नोति। अतोभिस ऐस् इति सूत्रम्। अतोभिस ऐस् इति सूत्रस्य को अर्थः? अकारादुत्तरस्य, इत्युक्ते तपरकरणं वर्तते। ह्रस्वस्य अकारस्य अनन्तरं विद्यमानस्य भिसः स्थाने ऐसादेशो भवति। इत्येवं स्थिते खट्वा इत्यत्रापि तत् प्राप्नोति भिस् भावः। कुतः? खट्वा इत्यत्र योजम् आकारः विद्यते, स आकारः एवं विभजयितुं शक्नुमः वयं। कथं? ह्रस्वः च ह्रस्वः च, अकारः च अकारश्च इति कृत्वा आ, अ च अश्च अश्च आ इति कृत्वा अत्र उत्तरखण्डे अकारः वर्तते, सः ह्रस्वः इति कृत्वा भिसः स्थाने ऐस् भावः प्राप्नोति। अयम् अपरश्च दोषः। खट्वाभिः इत्यत्र खट्वैः इति रूपं किमपि सिद्ध्यते, तत् अनिष्टम्। आकारे अकारः विद्यते इति अतोभिस ऐस् इति सूत्रस्य सञ्चारेण भिसः ऐसादेशः प्राप्नोति इति अपरः दोषः। अन्यच्च दीर्घे द्वित्वम्। दीर्घे द्वित्वम् अत्र किं भवति? द्वौ ह्रस्वौ दीर्घे समाह्रियेते इति दीर्घे द्वित्वव्यवहारः। इदानीम् एकः दीर्घः वर्तते, यथा आ इति। तत्र आ इत्यत्र एकः अकारः, सः अच्, अपरश्च अकारः, सोऽपि अच्। एतेषाम् अथवा एतयोः वर्णयोः समाहारः आ इति दीर्घः इत्युक्त्वा आकारे दीर्घे द्वयोः वर्णयोः समाहारः वर्तते इति कृत्वा द्व्यत्वं दीर्घे भवति। द्व्यत्वं दीर्घे भवति। अतः अयं दोषः। इत्युक्ते आकारे दीर्घे द्व्यत्वव्यवहारः भवति। तेन किं भवति इति चेत् वाचा तरति इति प्रयोगे नोद्व्यचष्ठन् इति सूत्रं वर्तते। अष्टाध्यायी अस्ति इति मन्ये सर्वेषां पार्श्वे। तत्र कृपया चतुर्थाध्यायस्य चतुर्थपाद इदं सूत्रं वर्तते, नोद्व्यचष्ठन् इति। कृपया पश्यन्तु। तत्र तरति इति वर्तते अनुवृत्तिः। आदौ एव रति नोद्व्यचष्ठन् इति सूत्रम्। तत्र नौ इति शब्दात् द्वेचः शब्दात् द्वौ अच् यस्य शब्दे यस्मिन् शब्दे वर्तते तादृशेभ्यः प्रातिपदिकेभ्यः किं भवति? ठन् इति प्रत्ययः भवति। कस्मिन् अर्थे? तरति इत्यस्मिन् अर्थे। तत्र तेन इति अनुवृत्तिर्भवति। तत् उपरि पश्यन्तु। तत्र तेन इति शब्दस्य अनुवृत्तिरस्ति, वर्तते वा? द्वितीयसूत्रे तेन दीव्यति खनति। तेन दीव्यति खनति जयति जितम् इति सूत्रात् तेन इति वर्तते। तरति इति मध्ये सूत्रं वर्तते, इति सूत्रं वर्तते। तदनन्तरम् इदं सूत्रं नोद्व्यचष्ठन्। नौद्व्यचः पञ्चमी विभक्तिः। नौ इति शब्दात् द्व्यच शब्दात्। द्व्यचः इत्युक्ते यस्मिन् प्रातिपदिके अच् द्वयं वर्तते, तस्मात् प्रातिपदिकात्। कस्मिन् अर्थे? तृतीयासमर्थात् प्रातिपदिकात्
तरति इत्यस्मिन् अर्थे किं भवति ठन् इति प्रत्ययः भवति इति सूत्रम्। यदि नौ इति शब्दं वर्तते अथवा बाहु इति पदं वर्तते, बाहु इति पदं वर्तते, बाहु इत्यस्मिन् पदे कति अचः सन्ति? द्वौ। अतः द्व्यच् इति पदं, द्व्यच् पदम् इदं खलु, द्व्यच्कं पदं। तस्मात् प्रातिपदिकात् बाहुभ्यां तरति बाहुकः इति भवति, बाहुकः इति भवति रूपं। बाहुकः इति कः भवति? यः बाहुभ्यां तरति, यः स्विमिङ्ग् करोति, नदीं यः बाहुभ्यां तरति सः बाहुकः। एवं तत्र इष्टं बाहुकः इत्यादिषु ठन् प्रत्ययः, ठन् प्रत्ययस्य प्राप्तिः तत्र इष्टा वर्तते। परन्तु यत्र वाचा तरति इत्यत्र वाच् इति पदं वर्तते, वाक् इति पदं। वाक् इत्यत्र आकारः विद्यते, सः आकारः अश्च अश्च इति आ इति कृत्वा तत्र यद्यपि दीर्घः सः द्व्यच् वर्तते तस्मिन्, नाम तस्मिन् आकारे अवर्ण द्वौ वर्णौ विद्येते इति कृत्वा तत्र द्व्यच् व्यवहारः, द्व्यच्कं व्यवहारः तावत् वाच् पदे भवति। द्व्यच् व्यवहारः तावत् वाच् इत्यस्मिन् पदे अपि भवति। तेन किं भवति? वाचा तरति इत्यत्रापि ठन् प्रत्ययः प्राप्नोति, तद् इष्टं नास्ति। एते सर्वे दोषाः उक्ताः सन्ति। यदि वर्णेषु वर्णानां तेषाम् अवयवाः यदि गृह्यन्ते तर्हि एते दोषाः सम्पद्यन्ते। एकत्र अग्ने इह इत्यत्र वायो उदकम् इत्यत्र च सवर्णदीर्घप्राप्तिः, आलूय प्रणीय इत्यादिषु ह्रस्वाश्रयः तुक् प्राप्नोति, खट्वाभिः इत्यत्र भिसः ऐस् प्राप्नोति, वाचा तरति इत्यत्र द्व्यज् लक्षणः ठन् प्राप्नोति इति एते सर्वे दोषाः सङ्गृह्यन्ते। कुत्र, कस्मिन् पक्षे एते दोषाः? यदा वर्णेषु वर्णानाम् अवयवाः ये सन्ति ते अवयवत्वेन यदि गृह्यन्ते अथवा पृथक् वर्णरूपेण यदि गृह्यन्ते ते तदा एते दोषाः। तत्र अचित्वव्यवहारः भवति, एकत्वद्वित्वादिव्यवहारः भवति, एवं अकारः इकारः इति एवं तेषां स्वरूपव्यवहारश्च भवति इति चेत् तर्हि एते दोषाः सम्पद्यन्ते। अवगतं वा? इदानीं किं केवलं दोषाः एव सन्ति वा अथवा गुणाः अपि सन्ति वा इति चेत् ग्रहणे साधकविचारः। यदि ग्रहणं भवति, वर्णेषु ये वर्णावयवाः सन्ति, तेषाम् अवयवाः सन्ति, यदि ते वर्णग्रहणेन गृह्यन्ते तर्हि गुणाश्च सन्ति। के ते गुणाः? तस्मान्नुड्द्विहलः इति ऋकारस्यापि सङ्ग्रहः भवति। आनृधतुः आनृधुः, कृपोरोलः इति लत्वसिद्धिः, मातॄणाम् इत्यादिषु विरामसिद्धिः इति तत्र एतेषाम् उदाहरणानां सिद्धिः उक्ता अस्ति। पश्यामः, एकैकं पश्यामः। इदानीम् एकम् उदाहरणं साधयन्तु भवन्तः कृपया। नुप्सिद्धिः, नुडागमसिद्धिः। आनृधतुः इति एकं रूपम्। आनृधतुः इति कस्य धातोः किं रूपम्? ऋध इति धातुः वर्तते। ऋध इति धातोः लिट्लकारस्य प्रथमपुरुषस्य द्विवचनं रूपम्, द्विवचने इदं रूपम्। आनर्ध आनृधतुः आनृधुः इति। आनृधतुः इत्यत्र किं किं भवति वदन्ति वा? यः कोऽपि साधयति वा? महोदय अस्य अर्थः कः? ऋध आनृधतुः इति। आनृधतुः इत्यस्य वा? ऋधधातोः गत्यर्थो वा? गत्यर्थः इति मन्ये, गतिः इति मन्ये। पश्यामि वदामि। एकं निमिषम्।
ऋधुगतौ इति वा? ऋधुगतौ इति मन्ये, वदामि, भवन्तः साधयन्तु कृपया। हरि ओम्। स्क्रीन् न दृश्यते। ओ एवं, क्षम्यतां क्षम्यताम्। इदानीं दृश्यते वा? आं दृश्यते। हा, किं किं भवति? ऋदं वृद्धौ इति अस्ति महोदय। वृद्धौ इति, हा अस्तु, ऋधवृद्धौ, अस्तु, वर्धनम् इत्यर्थः। ऋद्धिः इति वा? ओ ऋद्धिः, समृद्धिः, ओ क्षम्यताम्। हा, उच्यताम् उच्यताम्, किं किं भवति अग्रे? ऋध इति धातुर्वर्तते, तस्य अनन्तरं लिट्लकारः, तस्य स्थाने लिटः किं भवति? द्वित्वं भवति। अतुस् इति प्रत्ययः, अतुस् प्रत्यये द्वित्वं भवति। द्वित्वं केन सूत्रेण भवति? लिटि धातोरनभ्यासः। वेरि गुड्। लिटि धातोरनभ्यासस्य इति सूत्रेण लिटि परतः अनभ्यासस्य धातोः द्विर्वचनं भवति। एवं च ऋध ऋध इति द्विर्वचनं प्राप्तं। ऋध ऋध अतुस् इति। तदनन्तरं पूर्वस्य द्विरुक्ते यत् पूर्वो भागः वर्तते तस्य किं नाम? अभ्यासः। पूर्वोऽभ्यासः। पूर्वोऽभ्यासः। इदानीम् अभ्यासस्य कार्यं कुत्र उक्तमस्ति? अभ्यासविषयकं कार्यं कुत्र उक्तमस्ति? अष्टाध्यायी वर्तते वा सर्वेषां पार्श्वे? कृपया तत्र सप्तमाध्यायस्य चतुर्थं पादं पश्यन्तु। लब्धं वा तत्पृष्टं? तत्र अत्र लोपोऽभ्यासस्य इति उक्तं वर्तते। 50 सूत्र भवतु। इदानीम् अत्र लोपोऽभ्यासस्य इति सूत्रं लब्धं वा चतुर्थपादे? सप्तमाध्यायस्य चतुर्थे पादे अत्र लोपोऽभ्यासस्य इति सूत्रं लब्धं वा? आम् 58। हा, ओ 50तमेव वा? भवतु। अग्रे अनुवर्तते कियत्पर्यन्तं? पादस्य समाप्तिपर्यन्तं। सप्तमाध्यायस्य चतुर्थपादस्य समाप्तिपर्यन्तम् अभ्यासविषयकम् इदं, तस्य अभ्यासस्य इत्यस्य अधिकारः पादस्य समाप्तिपर्यन्तं वर्तते। इत्युक्ते अत्र ये यानि सूत्राणि उक्तानि सन्ति तेषां नाम तत्र ये यानि कार्याणि भवन्ति तत् कुत्र भवन्ति? अभ्यासस्य भवन्ति, अभ्यासस्य स्थाने भवन्ति। भवतु वा? हा, इदानीं तत्र ऋध इति धातुर्वर्तते। तत्र मया किमपि स्ट्रैक् कृतं वर्तते। हा, अभ्यासे योऽयम् आदिः वर्तते स यदि हल् भवति सः शिष्यते, अनादिः हल् यदि भवति तर्हि सः लुप्यते इति हलादिशेषः इति सूत्रं वर्तते तत्र। हलादिशेषः। अभ्यासस्य इति अनुवृत्ते अभ्यासस्य आदिः हल् इत्युक्ते यदि आदौ हल् वर्तते चेत् तर्हि सः हल् शिष्यते, अन्ये यदि अनादि हल् भवति तर्हि तस्य लोपः भवति इति कृत्वा तस्य अदर्शनं भवति। अभ्यासस्य धकारः योऽयं वर्तते तत्र सः गतः। इदानीं किमस्ति? ऋध अतुस् इति वर्तते। अस्ति वा एवम्? आम्। हा, इदानीं ऋकारस्य अकारादेशः करणीयः। किं रूपम् अस्माकम्? आनृधतुः इति रूपं साधनीयम्। इदानीम् आनृधतुः इति साधनीयं। तत्र ऋ इति अभ्यासस्य
आकाररूपं साधनीयं वर्तते। तत्र अकारादेशः पूर्वं भवति। केन सूत्रेण? तत्र किमपि वर्तते वा पश्यन्तु। ऋकारस्य अकारादेशः भवति। ऋकारस्य षष्ठीविभक्तौ किं रूपं? ऋ इत्यस्य षष्ठीविभक्तौ किं रूपम्? उहु। उहु। उहु इति आरभ्य किमपि सूत्रं वर्तते वा तत्र पश्यन्तु। उरत् उरत् इति। वेरि गुड्। तत्र किम् अनुवर्तते? अभ्यासस्य। अभ्यासस्य इति अनुवर्तते। अन्यत् किम् अनुवर्तते? पश्यन्तु तत्र पूर्वं लिटि इत्यपि वर्तते वा? आम् वर्तते वा? न पश्यामि, अत्र न पश्यामि। अत्र नास्ति इति मन्ये। नास्ति वा तत्र उरत्? उरत् हलादिशेषः नास्ति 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 तत्र नास्ति। लिट् इति नास्ति। भवतु। अभ्यासस्य अभ्यासे स्थितस्य उहु इत्यस्य इत्युक्ते ऋकारस्य किं भवति? अत्। उहु अत्। अत् इत्युक्ते अकारादेशः। इदानीं ऋवर्णस्य स्थाने अण् प्रसज्यमानः किं भवति? उरण् रपरः। रपरः सन् प्रवर्तते इत्युक्ते अर् इति आदेशः भवति ऋकारस्य। अर् ऋध् अतुस्। इदानीं पुनः हलादिशेषः पुनः सञ्चरति। कुतः? इदानीम् अर् इति अभ्यासः। अभ्यासस्य आदौ हल् वर्तते वा अच् वर्तते वा? अच् वर्तते। इदानीं हल् यः वर्तते सः आदौ नास्ति इति कारणेन रेफस्य पुनः लोपः भवति। इदानीम् अभ्यासः कः? अ। उत्तरखण्डः कः? ऋध् अतुस्। अ ऋध् अतुस् इति अस्ति। अ ऋध् अतुस् इति अस्ति। इदानीम् अस्माकं किं रूपम् इष्टम्? आन् ऋधतुः इति। इदानीम् अकारस्य दीर्घः करणीयः वर्तते। दीर्घत्वं यथा कथञ्चित् सम्पादनीयम् अकारस्य। तत् कथं भवति? पश्यन्तु तत्र किमपि सूत्रं वर्तते वा? दीर्घ इणः किति। तदनन्तरं किं सूत्रम्? अत आदेः। आदेः का विभक्तिः अत्र? षष्ठी। षष्ठी। पंचमी षष्ठी। अतः इत्यत्र षष्ठी। अभ्यासस्य इति अनुवर्तते। अत्र लिटि इत्यपि अनुवर्तते वा? पश्यन्तु। आम्। केन सूत्रेण? व्यथो लिटि इत्यस्य। व्यथो लिटि। व्यथो लिटि। लिटि परतः आदेः अतः अभ्यासस्य किं भवति? दीर्घः भवति। इदानीम् अतुस् इति लिट् प्रत्ययः खलु? अतुस् लिटि परतः इदानीम् अभ्यासः कः? अकारः। तस्य अकारस्य आदौ विद्यमानस्य अकारस्य किं भवति? दीर्घः भवति। इत्युक्ते आ ऋध् अतुस् इति भवति। तदनन्तरम् एकम् अनन्तरं सूत्रम्। अत आदेः इत्यस्य अनन्तरं किं सूत्रम् उक्तम्? तस्मात् नुट् द्विहलः। तस्मानुड् द्विहलः इति सूत्रम्। तस्मानुड् द्विहलः इति सूत्रं वर्तते। महोदय रेकार्डिंग न प्राप्तः वा? क्षम्यताम्। सूत्रं वर्तते। अत आदेः तदनन्तरं सूत्रं तस्मानुड् द्विहलः इति। को अस्य सूत्रस्य अर्थः? तस्मात्। तस्मात् इत्युक्ते पूर्वं किं जातं? दीर्घः जातः। दीर्घभूतात्। तस्मात् दीर्घीभूतात् अभ्यासात्। तस्मात् इत्युक्ते दीर्घीभूतात् अभ्यासात् किं भवति? नुडागमः भवति। कस्य? द्विहलः। द्विहलः धातोः किं भवति? द्विहलः अङ्गस्य इत्यपि अनुवर्तते। द्विहलः अङ्गस्य किं भवति? नुट् इति आगमः भवति। इदानीम् आकारः दीर्घः जातः। अत आदेः इति सूत्रेण
आकारः दीर्घत्वेन परिवर्तितः, दीर्घीभूतः अयम् आकारः। तस्मादनन्तरः विद्यमानस्य अनन्तरे विद्यमानस्य ऋध् इत्यस्य किं भवति? नुड् इति आगमः भवति। नुडागमः कस्य भवति? यत्र द्विहल्त्वं भवति तत्र नुडागमः भवति। अत्र द्विहल् अस्ति वा? अत्र ऋध् इत्यत्र नास्ति। नास्ति। कुतः? धकारः हल्, ऋकारः अच्। एकः एव हल् अस्ति अत्र। हल् वर्णः तावत् एक एव अस्ति। यदि हल् एकः एव वर्तते तत्र द्विहल्त्वाभावात् अत्र नुडागमस्य प्राप्तिः नैव भवति। यदि वयं ऋकारान्तर्गतस्य रेफस्यापि हल्त्वेन परिग्रहणं कुर्मः तर्हि अत्र द्विहल्त्वं भवति वा? ऋ इति वर्णे एकः अच् भागः अपरः रेफः इति एवं विभागं कुर्मश्चेत् तदा ऋवर्णे अपि रेफः वर्तते, स रेफः हल्। ऋकारे एकः हल्, धकारश्च अपरः हल् इति कृत्वा द्विहल्त्वं ऋध् इत्यत्र भवति वा? आम् भवति। इदानीं द्विहल्त्वं ऋध् इत्यत्र अस्ति इति कारणेन किं भवति? तस्मानुड् द्विहलः इति नुट् सिद्धिर्भवति। आन् ऋधतुः। नुट् इत्यत्र नकारः अवशिष्यते। नुट् टित्वात् पूर्वं भवति, ऋधः पूर्वं भवति। आन् ऋध् अतुस् आन् ऋधतुः इति रूपं भवति। अवगतं वा? आन् ऋधतुः इति सिद्धये अस्माभिः किं करणीयं भवति? ऋकारे रेफस्य अवयवत्वेन ग्रहणम् अवश्यं करणीयं, नो चेत् आन् ऋधतुः इत्यत्र नुट् सिद्धिः नैव सिद्ध्यति, नुडागमः नैव सिद्ध्यति। नुडागमसिद्धये ऋकारे अवयवस्य अवयवग्रहणेन ग्रहणं कर्तव्यम्। अवयवग्रहणेन ग्रहणं यदि चेदस्ति तर्हि आन् ऋधतुः इति इष्टसिद्धिर्भवति। अतः अवयवेषु नाम सन्ध्यक्षरेषु अवयवग्रहणम् अवश्यं कर्तव्यम् इति प्रयोजनम् अवयवग्रहणस्य। अवगतं वा? अवगतम्। अस्य सम्पूर्णम् अत्र विवरणम् अत्र दत्तमस्ति। पुनः पश्यन्तु। ऋध् अतुस् इति स्थिते लिट्लकारः प्रथमपुरुषः द्विवचनं, तत्र ऋध् ऋध् अतुस् लिटिधातोरनभ्यासस्य यथा उक्तम् इति द्विर्वचनं। पुनः अभ्यासस्य इत्यधिकारे हलादिशेषः इति धकारस्य लोपः। अर् ऋध् अतुस् उरत् इति अभ्यासस्य उः, अभ्यासस्य ऋकारस्य उः अकारादेशः, पुनश्च हलादिशेषः। अत आदेः इति अभ्यासस्य दीर्घः आ ऋध् अतुस्, तदनन्तरं तस्मान्नुड् द्विहलः इति सूत्रेण नुडागमः। एतत् सर्वं तत्र सूत्रसञ्चारः। एतेन आन् ऋधतुः इति सिद्धये अस्माभिः सन्ध्यक्षरेषु अवयवग्रहणं कर्तव्यम्, अङ्गीकरणीयम् इति उक्तम्। एवमेव लत्वसिद्धिः बहुधा श्रुतं, कृपोरोधः इति सूत्रं, ऋलृक् इति सूत्रे। कृपोरोल इत्यत्र किम् उक्तं? कृपः इति धातोः ऋकारे रेफश्रुतेः लत्वश्रुतिर्भवति इत्युक्तं खलु? कल्पनं, क्लृप्तः, क्लृप्तवान् इत्यादिषु, प्रक्लृप्तिः इत्यादिषु कृप इति ऋवर्णे रेफस्य अङ्गीकारः कृतः। स अङ्गीकृतः इति कारणेन तस्य रेफस्य स्थाने लकारस्य आदेशो भवति, रेफश्रुतेः लत्वश्रुतिर्भवति इति कृत्वा कृपोरोलः इति सूत्रसञ्चारः सिद्ध्यति। यदि ऋ इति वर्णे कश्चन अवयवः नास्ति, ऋ इति कश्चित् विलक्षणः एकः प्रत्येकः वर्णः इति चेत् अङ्गीकुर्मः, तर्हि तत्र रेफश्रुतेः लत्वश्रुतिर्भवति इति सूत्रम् असङ्गतमेव भवति। अतः कृपोरोलः इति सूत्रसिद्धये अस्माभिः किम् अङ्गीकरणीयम्? वर्णेषु तेषाम् अवयवाः अपि वर्णान्तरसदृशाः ये सन्ति ते अवयवत्वेन ग्रहणं कर्तव्यं, तेषाम् अवयवरूपं स्थानं वर्तते इति अङ्गीकरणीयम् इति अवयवग्रहणे गुणः। अवगतं वा? अवगतम्।
इति सर्वत्र भवति। एवं करणीयम् इति। यत्र यत्र दीर्घः यत्र यत्र ह्रस्वः दोषाः अपि परिगणिताः। एवं गुणाश्च परिगण्यन्ते अत्र। अयं गुणः नुट्सिद्धिः गुणः, लत्वसिद्धिः गुणः, अन्यः अपि विनामसिद्धिः इति वर्तते। विरामः नत्वं भवति खलु। नत्वं रसाभ्यां नोणः समानपदे इति सूत्रेण नत्वं नकारस्य नकारादेशः क्रियते। रामाणां वनानाम् इत्यत्र न भवति, रामाणाम् इत्यत्र भवति। एवं खलु। षष्ठीविभक्तेः बहुवचनं यत्र नकारः तत्र न इत्यस्य टवर्गपञ्चमस्य टवर्गपञ्चमः भवति आदेशः। तस्य आदेशस्य विनाम इति संज्ञा वर्तते। पूर्वेषाम् आचार्याणाम् इयं संज्ञा आसीत्, विनाम इत्युच्यते। विनाम इत्युक्ते नत्वसिद्धिः। इदानीं मातॄणाम् इति उदाहरणं। मातॄणाम् इत्यत्र किं भवति? मातृ इति पदं, नाम इति विभक्तिः, नामि परतः दीर्घो भवति, मातृ इति भवति नामि इति सूत्रेण। मातृ नाम इति स्थिते तत्र नकारस्य नकारादेशः भवति रसाभ्यां नोणः समानपदे इति सूत्रेण। कदा भवति रसाभ्यां नोणः समानपदे? रसाभ्यां नोणः समानपदे इति सूत्रं कदा सञ्चरति? नत्वं कदा भवति? यदा तत्र रेफः अथवा षकारः विद्यते, तस्मात् परे विद्यमानस्य तस्मादनन्तरं विद्यमानस्य नकारस्य नत्वं भवति। इदानीं मातृ इत्यत्र रेफः अस्ति वा? ऋ इति अच् वर्णः, सः रेफः नास्ति। षकारोऽपि नास्ति मातृ इत्यत्र। परन्तु अत्र नाम इत्यस्य नकारस्य नाम इति रूपम् इष्टं। नत्वसिद्धिः विनामसिद्धिः इष्टा वर्तते अत्र। तत् सिद्धये किम् अङ्गीकुर्मः? ऋ इति योऽयं ऋवर्णः, तत्र एकः रेफः वर्तते। ऋ इति वर्णे अवयवभूतः रेफः वर्तते। तस्मात् रेफादनन्तरं विद्यमानस्य नकारस्य नत्वं भवति मातॄणाम्। एवं विनामसिद्धिः नाम नत्वसिद्धिः कदा भवति? यदा ऋकारे रेफस्य अङ्गीकरणं कुर्मश्चेत्। अवयवग्रहणेन यदि तस्य ग्रहणं भवति तदा एतत् सर्वं सिद्ध्यति। विरामसिद्धिः, लत्वसिद्धिः, नृडागमसिद्धिः इति एतत् त्रितयं तावत् तत्र ग्रहणे साधकानि एतानि गुणाः। अवयवग्रहणे नाम सन्ध्यक्षरेषु अवयवग्रहणं यदस्ति तस्य ग्रहणं यदि कुर्मः, अवयवग्रहणम् अवयवत्वेन यदि गृह्णीमः, तत्र एतेषाम् उदाहरणानां सिद्धिर्भवति। अतः एते गुणाः सन्ति अवयवग्रहणस्य इति एवम् उक्तं। दोषाः अपि परिगणिताः, एवं गुणाश्च परिगणिताः। अवगतं वा? पुनः तस्य सङ्कलनं कृतं। ग्रहणे साधकविचारः। तस्मान्नुड्द्विहलः इति ऋकारस्यापि सङ्ग्रहः भवति। आन्द्रधतुः आन्द्रधुः इति। कृपोरोलः इति लत्वसिद्धिर्भवति। क्लुप्तिः प्रक्लुप्तिः इत्यादिषु रेफश्रुतेः लत्वश्रुतिः तदा एव भवति यदा ऋवर्णे रेफं मन्यामहे वयं। ऋ इति वर्णे रेफोऽपि वर्तते इति यदा अङ्गीकुर्मः तदा एतत् सर्वं सिद्ध्यति। मातॄणाम् इत्यादिषु विनामसिद्धिः, नत्वसिद्धिः, विनाम इत्युक्ते नत्वं, तत् सिद्धिर्भवति। एवं च अस्माभिः किं किं दृष्टं? साधकान्यपि दृष्टानि, एवमेव दोषाः अपि बाधकान्यपि दृष्टानि। यानि च ग्रहणे साधकानि तान्येव अग्रहणे बाधकानि, यानि च ग्रहणे बाधकानि तान्येव हि साधकानि अग्रहणे। इत्युक्ते एकारे यदि अकारम् इकारं च मन्यामहे, अ इ इति उभयं वर्तते इति मन्यामहे, तदा अयं दोषः भवति कदा? कदा दोषः भवति? यदा वयम् अग्ने इह इत्यत्र दोषः कदा भवति?
यदि अवयवग्रहणं भवति भवति यदा ग्रहणं भवति तदा दोषः, यदा न भवति तदा दोषः नास्ति। साधकानि एकारे अवयवग्रहणं नास्ति इति सिद्धान्तश्चेत् तर्हि अत्र दोषः अस्ति वा? अग्ने इह इत्यत्र न न दोषो नास्ति। सो अयं दोषः ग्रहणे वर्तते, अग्रहणे नास्ति। एवमेव यत् साधकत्वेन उक्तं, नाम तस्मान्नुट् द्विहलः इत्यत्र ऋ इति वर्णे रेफस्य ग्रहणम् अस्ति वा न वा? आम् अस्ति। अस्ति तदस्ति, अतः नुट् सिद्धिर्भवति। यदि ऋकारे अवयवस्य ग्रहणं नास्ति इति मन्यामः तर्हि यत् साधकम् उदाहरणरूपेण प्रदर्शितं गुणरूपेण तत्र दोषः भवति। यदि अङ्गीकुर्मः तर्हि अग्नेयः इत्यत्र दोषः भवति। अनङ्गीकारे अग्नेयः इत्यत्र अदोषः, तस्मान् आनृधतुः इत्यत्र दोषः। एवं यानि च ग्रहणे साधकानि तस्मान्नुट् द्विहलः इत्यादिषु साधकानि उक्तानि तान्येव दोषानि भवन्ति अग्रहणे। तेष्वेव स्थलेषु एते सर्वे ये परिगणिताः गुणाः ते सर्वे दोषरूपेण परिवर्त्यन्ते। यानि च दोषरूपेण प्रकीर्तितानि तानि सर्वाणि गुणानि भवन्ति, अदोषाः भवन्ति। दोषत्वेन परिगणितानाम् अदोषत्वं, साधकत्वेन परिगणितानाम् असाधुत्वम्। एवं च ग्रहणाग्रहणे विचारः परिकीर्तितः। अवगतं वा? अवगतम्। नाम हिंदी में बताएं तो ये ऐसा दोष है जिसको एक वस्तु को दो तरफ से बांधा गया है, परंतु वो किसी एक ही ओर बांध सकता है। अगर एक तरफ बांधेंगे तो दूसरा छूटेगा, तो दूसरी तरफ बांधेंगे तो पहला छूट जाएगा। तो ये अगर दोष मानेंगे तो इसके जो सारे गुण हैं वो सारे छूट जाएंगे। दोष है अतः इसका अंगीकार मत कीजिए, अवयवों का ग्रहण मत कीजिए, ऐसे करेंगे तो इसके सारे जो गुण हैं वो सारे छूट जाएंगे। चलो साधक हैं, इसके उदाहरण बहुत से बनते हैं, तो इस कारण इसके अवयव ग्रहण से ग्रहण करेंगे तो उसको ग्रहण करेंगे तो इसके सारे दोष आ जाएंगे। तो इस कारण कोई एक संभव है, या तो आप उसको छोड़ें, अवयव ग्रहण को छोड़ दें, या तो ग्रहण करें। तो आप छोड़ेंगे तो इसके उदाहरण जो हैं उस पर आपको कुछ प्रयत्न करना पड़ेगा। तो या तो ग्रहण करेंगे तो उसके जो दोष हैं उसको समाधान करना पड़ेगा। तो ये स्थिति है। अवगतम? तो अयं गुणः ऋकारे एव दृश्यते। सत्यं सत्यं, हाँ सम्यक् नाम अवलोकितं भवद्भिः। एते सर्वे गुणाः ये परिकीर्तिताः सन्ति ते सर्वे गुणाः ऋकारविषयकाः सन्ति। तस्मान्नुट् द्विहलः इत्यत्रापि ऋकारः, कृपोरोलः इत्यत्रापि ऋकारः, मातॄणाम् इत्यत्रापि ऋकारः इत्युक्तौ ऋकारविषये एव द्वित्वम् अथवा अवयवग्रहणम् इष्टम्। अन्येषु वर्णेषु अवयवग्रहणम् इष्टं नास्ति। सम्यक् अवलोकितं भवद्भिः। तदेव अग्रे समाधानरूपेण दृश्यते। अतः साधकत्वम् इति चेत् पश्यामः तर्हि तत्सर्वं ऋवर्णे एव भवति। साधकानि सर्वाणि तावत् ऋकारस्य एव भवन्ति साधकानि, अन्येषां तावत् दोषाः एव। अन्यत्र वर्णेषु ये अवयवग्रहणं यदि चेत् भवति तर्हि सर्वत्र दोषाः भवन्ति। अतः उच्यते वृत्तिः किमस्ति वृत्तौ वर्णेषु ये वर्णैकदेशाः वर्णान्तर समान आकृतयः तेषु तत्कार्यं न भवति इति। इत्युक्ते वर्णेषु ये वर्णैकदेशाः, एकदेशः अवयवः, वर्णेषु ये एकदेशः इत्युक्तौ अवयवः, वर्णेषु ये वर्ण एकदेशाः वर्ण अवयवाः ते कथं सन्ति? वर्णान्तर समान आकृतयः। यथा एकारे अकारः इकारः इति इकार सदृशः अयम् इकारः, शुद्धः इकारः वर्तते। इह
इति इत्यादिषु इकारः शुद्धः वर्तते। तत् सदृशः अयम् इकारः, एकारे इकारः वर्णान्तर समान आकृतयः समानस्वरूपः तेषु अवयवेषु तत्कार्यं तत् वर्णान् अन्यवर्णस्य यत् कार्यम् उक्तम् इकारे उक्तं कार्यम् अस्मिन् अवयवे न भवति, तत्कार्यं नैव भवति, तेषु तत्कार्यं नैव भवति। वर्णेषु ये वर्णैकदेशाः वर्णान्तर समान आकृतयः तेषु वर्णैकदेशेषु तत्कार्यं वर्णान्तरोक्तं कार्यं न भवति। अवगतं वा? उदाहरणं अवगता वा? ददातु, उदाहरणं ददातु। यत् एकारे इकारः वर्तते। आम्। शुद्ध इकार सदृशः अयम् इकारः। अ प्लस इ अयम् इकारः शुद्ध इकारः एकः वर्तते। इति अग्नि इत्यत्र इकारः, इति इत्यत्र इकारः शुद्धः इकारः। इदानीम् एकारः वर्तते यत्र साक्षात् इकाररूपेण श्रवणं नास्ति तस्य। एकारस्य अवयवभूतः इकारः, शुद्धः इकारः नास्ति। अस्मिन् अवयवे नाम अस्मिन् एकारे योऽयम् अवयवभूतः इकारः वर्तते सः वर्णान्तरसदृशः वर्तते। शुद्ध इकार सदृशः अयम् इकारः। दूसरा जो वर्णांतर है जो शुद्ध इकार है, I got it, yeah. तो वर्णांतर सदृशः अयम् इकारः अस्मिन् अवयवे तत्रोक्तं कार्यं वर्णान्तरे उक्तं कार्यम् इकारे उक्तं कार्यम् अथवा इकारस्य उक्तं कार्यम् अस्मिन् वर्णान्तर सदृशे अवयवे नैव भवति। अवगतं वा? अवगतम्। एकारे विद्यमानस्य इकारस्य इकारे उक्तं कार्यं न भवति। एकारे विद्यमानः इकारः वर्तते, एकारे एकः इकारः वर्तते, स इकारः शुद्ध इकार सदृशः। दृश्यते वा? न दृश्यते। इदानीं दृश्यते वा? न, इदानीमपि न दृश्यते। स्क्रीन् शेरिंग भवति वा न वा? न भवति। ओ क्षम्यताम्। आम्, दृश्यते। वर्णेषु ये वर्णैकदेशाः वर्णान्तर समान आकृतयः तेषु वर्णैकदेशेषु तत्कार्यं इत्युक्ते प्रधाने इकारे वर्णान्तरे उक्तं कार्यं न भवति। इकारे उक्तं कार्यम् एकारे विद्यमानस्य इकारस्य न भवति। कुतः? तस्य कारणमुच्यते। तच्छायानुकारिणः हि हिते। एते ये इकार अवयवे विद्यमानाः इकारः उकारादयः सर्वे ते सर्वे किं भवन्ति इति चेत् ते साक्षादिकारः नास्ति, साक्षादुकारोऽपि नास्ति। तर्हि तच्छायानुकारिणः तच्छायाम् अनुकुर्वन्ति। इकारस्य छायाम् अनुकुर्वन्ति, साक्षात् इकारः एव नास्ति। एकारे विद्यमानः इकारः सः इकारस्य छायारूपः, साक्षादिकारः नास्ति। प्रतिमा तच्छायानुकारिणः हि ते न पुनः त एव। साक्षात् इकारः एव न, अपि तु ते तस्य छायाम् अनुकुर्वन्ति। अन्यच्च उक्तं तत्र पृथक् प्रयत्न निर्वर्त्यं हि वर्णम् इच्छन्ति आचार्याः। एतेषां यत् प्रयत्नं वर्तते, सन्ध्यक्षराणां यत् प्रयत्नं, सन्ध्यक्षरस्य नाम सन्ध्यक्षरः कः भवति? अजेव भवति, स्वराः एव सन्ति। ओ औ इति एते वर्णाः सन्ति। तेषां कः प्रयत्नः? विवृतमूष्मणां स्वराणां च इत्युक्तं खलु। स्वराणां तत्र विवृतत्वं प्रयत्नं।
तत्र विवृतप्रयत्नत्वं वर्तते इति कारणेन सर्वेषां स्वराणाम् आकारादारभ्य ह्रस्वमकारम् एकं विहाय अन्येषां सर्वेषामपि स्वराणां किम् उक्तं विवृतत्वम् अस्ति इत्युक्तं। विवृतत्वम् अस्ति, परन्तु एतेषां सन्ध्यक्षराणां यत् प्रयत्नं वर्तते तत्र किमपि विशेषत्वं तत्र आरोपितं वर्तते, तत्र विवरणं तत्र कृतं। किमिति चेत् पृथक् प्रयत्नसाध्यत्वं निर्वर्त्यं विवरणम् इच्छन्ति। एतेषां सन्ध्यक्षराणां तावत् निष्पत्तिः किञ्चित् आधिक्येन भवति। कस्य आधिक्यम् इति चेत् विवृतत्वस्य आधिक्यम्। आ इत्यस्य उच्चारणे यत् विवृतत्वं श्रूयते अथवा भवति ततोप्यधिकं विवृतत्वम् एकारे ऐकारे च। आ इत्यत्र विवारः अनुभूयते अस्माभिः खलु। आ इत्यत्र विवारः अनुभूयते। तत्र योऽयं विवारः अनुभूयते तदपेक्षया अधिकः विवारः अधिकतरः विवारः तावत् ऐ इत्यत्र अपेक्षते। विवृततरत्वम् इत्युक्तम्। ए इत्यत्र आ इत्यत्र च कश्चन विशेषः प्रयत्नभेदः वर्तते। विवारः अस्ति, परन्तु विवारे अपि तारतम्यं विद्यते। तारतम्यम् इत्युक्ते आ इत्यत्र योऽयं विवारः वर्तते सः विवारः अस्ति, परन्तु तदपेक्षया इतोपि विवृतत्वं तावत् एकारे ऐकारे ओकारे औकारे च। अतः एतेषां प्रयत्नं किञ्चित् पृथगेव अस्ति। अतः पृथक् प्रयत्ननिर्वर्त्यं हि वर्णम् इच्छन्ति आचार्याः। एवं च येषां वर्णानां प्रयत्नं येषां च स्थानं समानं भवति तत्र एव सावर्ण्यं खलु, तत्र एव ते गृह्यन्ते। ये सवर्णभूताः वर्णाः ते एव सुसवर्णान् गृह्णन्ति। एवमेव खलु नियमः। आकारः सुसवर्णान् गृह्णाति। कदा गृह्णाति? यदा अकारः आकारं गृह्णाति। कदा? यदि आकारः सवर्णो भवति तदा एव गृह्णाति। सवर्णः कदा भवति? तुल्यास्य प्रयत्नं सवर्णम् आसे एतेषां स्थानं प्रयत्नश्च समानः तदा एव अनयोः मिथः सावर्ण्यम्। सावर्ण्यं तदा भवति यदा एतेषां स्थानम् अन्यत् आभ्यन्तरप्रयत्नः एतद् उभयं समानं भवति तदा एव सावर्ण्यं भवति। ये सवर्णाः भवन्ति ते सवर्णग्रहणेन गृह्यन्ते। इदानीम् ऐकारे औकारे अथवा एकारे ओकारे च एव अकारः इकारश्च भवति। ते शुद्धविवरणाः भवन्ति वा इति चेत् न, विवृततराः एते। एतेषां विवारः इति एवं वर्तते प्रयत्नः स अन्येभ्यः आकार ईकारेभ्यः तावत् भिन्नः वर्तते। विवृततरत्वं वर्तते। विवृततरत्वे सति विवृतम् एकस्य विवृततरत्वम् अन्यस्य इदानीं समानः जातो वा? किं समानं? तुल्यत्वं जातं वा? इकारस्य एकारे विद्यमानस्य इकारस्य च परस्परं साम्यं वर्तते वा? वदामि। तुल्यं, तुल्यशब्दस्य को अर्थः? तुलया संमितं तुल्यं। तुलया संमितं तुल्यं। तुला इत्युक्ते तराजु, वेयिङ्ग् मिशिन्। तो यत्र उभयं समानं भवति तत् तुल्यं भवति। तुलया संमितं, तुलया संमितं तुल्यम्। इदानीम् इकारः, शुद्धः इकारः विवृतप्रयत्नवान्। एकारे इकारः विवृततरः। इदानीं विवृतः एकः, अपरः विवृततरः। इदानीं समानम् अस्ति वा, तुल्यं वर्तते वा? अत्र न तुल्यं वर्तते, तुल्यं नास्ति। अतः यदा तुल्यत्वं नास्ति अनयोः, शुद्ध इकारस्य एकारे विद्यमानस्य इकारस्य, तदा तौल्यं यदा नास्ति तर्हि सावर्ण्यमपि नास्ति। सावर्ण्यं नास्ति इति चेत् अण्ग्रहणेन इग्रहणेन अथवा इकारग्रहणेन एकारे विद्यमानस्य इकारस्य ग्रहणं नैव भवति।
आम् अवगतं वा? अवबोधामि। आम् हा। तो एवं च कृत्वा तुलया संमितं तुल्यं तौल्यं नास्ति कुतः इति चेत् एकारे विद्यमानस्य अकारस्य इकारस्य च अथवा ओकारे अकार उकारस्य च यत् विवारः इति योऽयं प्रयत्नः वर्तते, स प्रयत्नः शुद्ध अकारात् शुद्ध उकारात् शुद्ध अकारात् शुद्ध इकारात् च भिन्नः। कुतः इति चेत् एते वर्णाः अकारादयः वर्णाः विवृतप्रयत्नवन्तः, एकारादयः वर्णाः सन्ध्यक्षराणि यानि सन्ति ते वर्णाः तावत् विवृततरप्रयत्नवन्तः। विवृतस्य विवृततरस्य च तौल्यं नास्ति। तौल्याभावे तत्र किं न भवति? सवर्णग्रहणेन तेषां ग्रहणं नैव भवति। अतः तच्छायानुकारिणः एते न पुनः ते एव इत्युक्त्वा सर्वे दोषाः निवारिताः। यदि एकारे इकारोऽपि वर्तते इति मन्यामहे तदा अकः सवर्णे दीर्घ इति सवर्णप्राप्तिः अग्ने इह इत्यत्र। अग्ने इह इत्यत्र सवर्णप्राप्तिः कदा भवति? सवर्णदीर्घप्राप्तिः कदा भवति? यदा अकारस्य इकारस्य इह एकारे विद्यमानस्य इकारस्य इह इति इत्यत्र च इकारस्य मध्ये परस्परं किं भवति? अवर्णात् अथवा अकः उत्तरस्य सवर्णे अचिपरतः सावर्ण्यम् अपेक्षितं तत्र। इदानीं सावर्ण्यमेव नास्ति इत्युक्तम्। सावर्ण्यमेव नास्ति इत्युक्तत्वात् किं न भवति? अग्नेयः इत्यत्र सवर्णदीर्घप्रसङ्गः नास्त्येव, दोषः नास्ति, सन्धिर्न भवति। अग्नेयः इत्यत्र दोषः नास्ति। वायो उदकम् इत्यत्र वायो प्लस् उदकं तत्रापि एकादेशः नैव भवति। अत्र एवं कृत्वा ये तत्र दोषाः परिगणिताः ते सर्वेपि दोषाः निवारिताः। कथं? वृत्तिकारेण उक्तं वर्णेषु ये वर्णेकदेशाः सन्ति ते वर्णान्तरसमानाकृतयः सन्त्यपि ते तेषु तत्कार्यं नैव भवति। अवयवेषु वर्णेकदेश अवयवेषु किं न भवति? वर्णेकदेशाः ये सन्ति तेषु अवयवेषु तत्र उक्तं कार्यं नाम प्रधाने उक्तं कार्यं अवयवेषु न भवति। कुतः इति चेत् तत्र तच्छायानुकारिणः एते वर्णाः न पुनः ते एव। ये अवयवाः ये सन्ति ते तेषां छायाम् अनुकुर्वन्ति। अकारसदृशम् अकारसादृश्यम् इकारसादृश्यं च आवहन्ति, परन्तु साक्षात् अकारः साक्षादिकारः एकारे वर्तते इति न। अन्यच्च उक्तं तेषां प्रयत्ने भेदः वर्तते। शुद्ध अकारस्य उच्चारणे शुद्ध आकारस्य शुद्ध इकारस्य च उच्चारणे योऽयं प्रयत्नः भवति तस्मात् भिन्नः प्रयत्नः एकारे ऐकारे च। एकारे विवृततरत्वं प्रयत्नः, ऐकारेपि एवमेव। इकारादिषु तावत् केवलं विवृतत्वम्। एवं च एवम् इष्टिः आचार्यस्य इष्टिर्वर्तते। एकारे ऐकारे च विवृततरत्वम् अपेक्षितम् इति कृत्वा तत्र एतेषाम् आचार्याणाम् इष्टिः। अतः सावर्ण्यं नास्ति, सावर्ण्याभावे एते दोषाः अपि न भवन्ति। तर्हि ये गुणाः उक्ताः खलु ऋकारविषये, कृपोरोलः, तस्मान्नुड्द्विहलः, अन्यत् मातॄणाम् इत्यादिषु विरामसिद्धिः इति, तेषां किं करणीयं? तत्र ये गुणाः सन्ति तत्र ऋकारे ऋवर्णे तावत् ऋकारस्य अवयवत्वेन ग्रहणम् अस्ति वा नास्ति वा चेत् अस्ति इत्युक्तं खलु, अपेक्षितम् इति उक्तं खलु। तदा तस्य तत्र ये यत्र दोषाः सन्ति नाम यदि न भवति अवयवेषु ग्रहणम् अवयवानां ग्रहणं सन्ध्यक्षरेषु अवयवानां ग्रहणं न भवति इति चेत् तर्हि ऋकारे दोषः एव। ऋकारे रेफः नास्ति इत्येव। यदि ऋकारे रेफः नास्ति तर्हि मातॄणाम् इत्यत्र नत्वसिद्धिः कथं भवति? तस्मान्नुड्द्विहलः इति नुडागमः कथं भवति? ऋकारे रेफः नास्ति इति चेत् अङ्गीकुर्मः, तर्हि तत्र कथं व्यवहारः इति चेत् तस्मान्नुड्द्विहलः इति सूत्रस्य अनन्तरम् अश्नोतेश्च इति एकं सूत्रं वर्तते।
अष्टाध्यायी चेदस्ति तर्हि पुनः पश्यन्तु तत्र अश्नोतेश्च तस्मानुद्विहलः अश्नोतेश्च इति सूत्रं तत्रैव अस्ति। अश्नोतेश्च इति सूत्रेण नुडागमः विद्यते। अश् इति धातोः अपि नुडागमः क्रियते। तत्र ज्ञापकं किमपि उक्तमस्ति। तद् ज्ञापकस्य विवरणम् अत्र अहं न दास्यामि इदानीं समयाभावात्। प्रसङ्गः अन्यत्र नाम अन्यप्रसङ्गः आयते अत्र, तद् मास्तु, प्रसङ्गान्तरं भवति। अतः तस्मानुद्विहलः इति सूत्रस्य अपेक्षा नास्ति। तत्र अश्नोतेश्च इति एकेनैव सूत्रेण सर्वमिष्टं सिद्ध्यति इति ज्ञापकम् उक्त्वा द्विहल् इति सूत्रस्य, द्विहल् इति पदस्य तस्मानुद्विहलः इति सूत्रे द्विहल् इति पदस्य एतादृशं द्विहल्त्वमपि अङ्गीकरणीयम् इति किञ्चित् ज्ञापकं तत्र ज्ञापितं वर्तते। यदा प्रसङ्गः भवति तत् सा वदामि। एवं च तस्मानुद्विहलः इति सूत्रेण तत्र ऋकारस्य आनृधतुः आनृधुः इत्यत्र इष्टसिद्धिर्भवति इति ज्ञापकेन साधितं तत्र। अन्यत् रसाभ्यां नोणः समानपदे इत्यत्र ऋकारग्रहणं कर्तव्यम् इति वार्तिकम् उक्तम्। ऋकारस्य ग्रहणं कर्तव्यम् इति ज्ञापकम् उक्तं, वार्तिकमेव उक्तं मातॄणाम् इति विषये। कृपोरोलः इत्यत्र तावत् कृपः रः लः इति उक्तमेव साक्षात् षष्ठी। कृपो रः लः इति तत्र वचनसामर्थ्यात् तत्र रेफस्य अङ्गीकारः करणीयः। कृपधातोः रेफः इत्युक्तमेव। कृपधातोः रेफः नास्ति, कुत्रापि न भवति। कृपधातोः रेफत्वं कदा भवति? यदा वयं ऋवर्णे रेफम् अङ्गीकुर्मः चेत् तदा भवति। अतः वचनसामर्थ्यात्, षष्ठी वचनसामर्थ्यात् तत्र षष्ठीविभक्तेः सामर्थ्यात् तत्र रेफश्रुतिर्वर्तते इति कृत्वा तत्र तस्यापि परिहरणं भवति। एवं च कृत्वा वर्णेषु वर्णान्तरसमानाकृतयाः ये अवयवाः सन्ति तेषाम् अवयवत्वेन ग्रहणं न भवति इति सिद्धान्तम्। एतत् सर्वं मनसि अस्ति, अतः वृत्तौ एवम् उक्तम्। वृत्तौ तावत् भवन्तः पुस्तकं यदि चेदस्ति भवतां पार्श्वे काशिकावृत्तिर्यदि चेदस्ति तर्हि किम् उक्तं पूर्वं? तत्र वृत्तिः कथमस्ति? श्लोकस्य परिसमाप्तिः भवति। प्रत्याहारेऽनुबन्धानां कथमतिग्रहणेषु न आचारादप्रधानत्वात् लोपश्च बलवत्तरः इत्यस्य अनन्तरं वर्णेषु ये वर्णैकदेशाः वर्णान्तरसमानाकृतयः तेषु तत्कार्यं न भवति इत्युक्तम्। एवमेव वृत्तिः। परन्तु तस्य पूर्वम् एतत् सर्वं चिन्तनीयम् अस्माभिः। वर्णेषु वर्णैकदेशाः वर्णान्तरसमानाकृतयः तेषु तत्कार्यं न भवति इति पङ्क्तेः पठनात् पूर्वम् अस्माभिः किं किम् अवलोकनीयम्? वर्णेषु ये वर्णैकदेशाः सन्ति तेषां वर्णग्रहणेन ग्रहणं चेत् भवति तर्हि के दोषाः के च गुणाः इति एतत् सर्वम् अवलोक्य इमां पङ्क्तिं यदि पश्यामः तर्हि इयं पङ्क्तिः सुष्ठु अवगम्यते। वर्णेषु ये वर्णैकदेशाः वर्णान्तरसमान आकृतयः तेषु तत्कार्यं न भवति। अग्ने इह इत्यादिषु दोषसद्भावात् तस्य निवारणं कथम् इति चेत् तस्य छायानुकारिणः प्रधानभूतानां वर्णानाम् एते अवयवाः छायाम् अनुकुर्वन्ति, पुनः ते एव न भवन्ति। अन्यच्च एकारस्य प्रयत्नं भिन्नं, इकारादीनां प्रयत्नं भिन्नं वर्तते। अतः भिन्नप्रयत्नवन्तौ एतौ, अतः सावर्ण्यमेव नास्ति। सवर्णग्रहणम्, अच्त्वग्रहणम्, अण्णितरूपेण ग्रहणम्, इत्त्वेन ग्रहणम्, एतत् सर्वं न भवति, किमपि न भवति। तो इयं स्थितिः। अवगतं वा? अवगतं। धन्यवादः। प्रश्नाः सन्ति वा? प्रष्टव्यं किमपि अस्ति वा? महोदय, एकार ऐकार ओकार वर्णाः वर्णेषु सन्धिः सन्ति एव। इकार अकार वर्णाः सन्ति एव एकारे, परन्तु कार्याणि न भवन्ति। परन्तु सन्ति, अक्षराः सन्ति। अक्षराः सन्ति एव। अकारे
एकारे अकारस्य श्रवणं भवति, इकारस्य च श्रवणं भवति। एकारे तथा नास्ति, परन्तु ऐकारे तावत् पार्थक्येन श्रोतुं शक्नुमः। ऐ इत्यत्र यदा ऐ इति ईकारस्य श्रवणं भवत्येव, अथवा ईकारस्य श्रवणं भवति वा न वा, परन्तु आकारस्य श्रवणं तु भवत्येव। ऐ ऐ इत्यत्र आ इत्यस्य श्रवणं तु भवत्येव, परन्तु अयं यो आकारः वर्तते एकारे अथवा ईकारे, स आकारः अथवा ईकारः तावत् शुद्ध ईकारसदृशः अथवा शुद्ध आकारसदृशः नास्ति इति एतेषां विवरणम्। तत्र आकारः वर्तते आ इ इति ए, परन्तु आ इ ए इति यद् भवति तत्र आ इत्यस्य इ इत्यस्य एकारे परिवर्त्यमानस्य आ इति वर्णस्य तावत् प्रयत्नं भिन्नमेव इति। यदा एकारः जायते एकारे जाते पुनः यदि तस्मिन् एकारे अवयवत्वेन यदि अवलोकयामः, अत्र इकारोऽपि वर्तते अकारोऽपि वर्तते इति यदा अवलोकयामः, तदा तस्मिन् इकारे एकारे जाते पुनः एकारान्तर्गतस्य इकारस्य कः प्रयत्नः इति चेत् तत्र प्रयत्नः भिन्नः। सः एकारः इदानीं विवृततरः, अतः एकारे विद्यमानस्य इकारस्य अन्येन इकारेण सह सावर्ण्यं नास्ति। कुतः? प्रयत्नभेदात्। अवगतं महोदय, तत्सर्वम् अवगतम्। अक्षराणि सन्त्येव सन्त्येव, तदेव ते एव इति न, ते तेषां छायामनुकुर्वन्ति। एकारे योऽयम् इकारः वर्तते सः साक्षादिकारः नास्ति। एकारे जाते योऽयम् इकारः श्रूयते स इकारस्य छाया या वर्तते तां छायामनुकुर्वन्ति।